च बुद्ध्याय च नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नम ऊर्वर्याय च खल्याय च नमो वन्द्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नम आशुकेणाय चाशुरताय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेहुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः सायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय चावर्याय च नमो वीर्याय चातप्याय च नमो वेग्याय च विद्युत्याय च नमो वर्ग्याय चावर्ग्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शम्भवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्याय च फेन्याय च नमः सिकत्याय च प्रभाज्याय च नमः किगौशिलाय च क्षालनाय च नमः कपर्दिने च पुलस्तये च नम इरिण्याय च प्रपथ्याय च नमो वृद्ध्याय च गोष्ठ्याय च नमस्तल्भ्याय च गेह्याय च नमो हृदयाय च निवेक्ष्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोल्लप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इकुकृतभ्यो धनसकल्भ्यश्च वो नमो नमो वः कीलिकेभ्यो देवानाग्निहृदयेभ्यो नमो विचिन्वकेभ्यो नमो विक्षिणत्केभ्यो नम आदिरेहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां माधेर्मारोन्मोचनः किञ्चनाममत इमा रुद्राय तव सेकपर्धिने क्षयद्वीराय प्रभरामहे मतिः यथा शमसद्विपदे चतुर्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवार्तस्य वेखजीतया नो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणक्तु परिपेक्षस्य दुर्मतिरगायोः वस्तिरामघवर्गस्तनुपमीढवस्तोकायतनयाय मृड मेढुष्टम शिवतम शिवो नः सुमना भव
परमेव रक्ष आयुधान् निधाय कृत्रिं वसान आचर पिनाकं विभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः शास्ते सहस्रको हेतयोऽन्यवस्मान् विवपन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम् एकाग्सहस्रयोजने वदन्वानि तन्मसि अस्मिन्महत्यर्णवेन्तरिक्षे भवा अधि एकाग्सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवग्गुं रुद्रा उपश्रिताः एकाग्सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः एकाग्सहस्रयोजने वदन्वानि तन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः एकाग्सहस्रयोजने वदन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः एकाग्सहस्रयोजने वदन्वानि तन्मसि जे पथं पथिरक्षय ऐलभ्रेदा आयुर्युतः एकाग्सहस्रयोजने वदन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रेकाहस्तानि खङ्गिणः एकाग्सहस्रयोजने वदन्वानि तन्मसि जेन्नेखु विविद्यन्ति पात्रेखु पिबतो जनान्न एकाग्सहस्रयोजने वदन्वानि तन्मसि ज एतावन्तश्च भूयागुसश्च दिशो रुद्रावितस्थिरे एकाग्सहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि एकाम्बरेखमिखवः येभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मोदश्चनो द्वेष्टितमेखाञ्जम्भेर्मः नमोऽस्तु रुद्रेभ्यो जेन्तर्क्षे जेखाम्बात इखवः येभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मोदश्चनो द्वेष्टितमेखाञ्जम्भेर्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याम् जेखामन्नमिखवः येभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मोदश्चनो द्वेष्टितमेखाञ्जम्भेर्मः ॐ भुः ॐ भुवः ॐ स्वः ॐ तत्सत्